गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। रथमध्यामश्वपूर्वां गजनाथ प्रबोधिनीं साम्राज्यप्रदायिनीं देवीं गजलक्ष्मीं नमाम्यहम्। गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते, गजलक्ष्मीं नमोऽस्तुते। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम्। धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम्। धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम्। धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते। धनमग्निर्धनं वायुः धनं भूतानि पञ्च च प्रभूतैश्वर्यसम्धात्रीं धनलक्ष्मीं नमाम्यहम्। धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते, धनलक्ष्मीं नमोऽस्तुते। पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम्। धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते। पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम्। धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते, धान्यलक्ष्मीं नमोऽस्तुते। पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं
पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते पृथ्वीगर्भसमुत्पन्न नानाव्रीहिस्वरूपिणीं पशुसम्पत्स्वरूपाञ्च धान्यलक्ष्मीं नमाम्यहम् धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते धान्यलक्ष्मीं नमोऽस्तु ते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते धैर्यलक्ष्मीं नमोऽस्तु ते न मात्सर्यं न च क्रोधः न भीतिर्न कोऽपि संशयः यद्भक्तानां विनीतानां धैर्यलक्ष्मीं नमाम्यहम् धैर्यलक्ष्मीं